चतुर्थोऽध्यायः इन्द्रादिस्तुतिः ध्यानम् ओ कालाभ्राभाङ्कटाक्षैररिकुलभयदाम् मौलिबद्धेन्दुरेखाम् शङ्खञ्चक्रम् कृपाणन्त्रिशिखमपि करैरुद्वहन्ते त्रिनेत्राम् सिंहस्कन्धाधिरूढान् त्रिभुवनमखिलम् तेजसा पूरयन्ते ध्यायेद्दुर्गाञ्जयाख्यान् त्रिदश परिवृताम् सेविताम् सिद्धिकामैः ऋषिरुवाच शक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च न्तुष्टुवुः प्रणतिनम्रशिरोधरांसाम् वाग्भिः प्रहर्ष पुलकोद्गम चारुदेहाः ते व्याययातमिदम् जगदात्मशक्त्याम् निःशेषदेवगणशक्तिसमूहमूर्त्याम् तामम्बिकामखिल देवमहर्षिपूज्याम् भक्त्यानतास्म विदधातु शुभा निशानः यस्याः प्रभावमतुलम् भगवाननन्तो ब्रह्माहरश्च न हि वक्तुमलम् बलम् च सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभभयस्य मतिम् करोतु या श्रीः स्वयम् सुकृतिनाम् भवनेष्वलक्ष्मीः पापात्मनां कृतधियाम् हृदयेषु बुद्धिः श्रद्धा सताम् कुलजनप्रभवस्य लज्जा तान् त्वान्नता परिपालय देवि विश्वम् किं वर्णयाम तव रूपमचिन्त्यमेतत् किञ्चातिवीर्यमसुरक्षय कारि भूरि किञ्चाहवेषु चरितानि तवाति यानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्तजगताम् त्रिगुणापि दोषैः न ज्ञायते हरिहराधिभिरप्यपार सर्वाश्रयाखिलमिदम् जगदम् च भूतम् अव्याकृता हि परमा प्रकृतिस्त्वमाद्या